इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः। अमृतांशोद्भवः इति आद्यं नाम। अमृतांशोः उद्भवः यस्मात् सः अमृतांशोद्भवः इति तत्र विग्रहो वक्तव्यः। तत्र पुराणकथानुसारेण पयोनिधिः क्षीरसागरस्य पयोनिधेः क्षीरसागरस्य मथनं यदा कृतं तदानीं चन्द्रः अभूत्। भगवतः सकाशात् भगवद्विभूतित्वेन चन्द्रमाः उत्पन्नः वर्तते। तस्मात् चन्द्रस्य उद्भवं प्रति हेतुः भगवान् इति कृत्वा अमृतांशोद्भवः इति भगवतः स्तुतिः क्रियते इति एकं व्याख्यानम्। अमृतांशुः इत्यत्र अमृतम् इति पदं वर्तते। अमृतम् इत्यत्र न मृतम् अमृतम् इति नञ् समासः। मृतभिन्नम् इत्यर्थः। यत् मृतं न भवति तद् अमृतं। मृङ् मरणे इति धातुः, ततः तन् प्रत्ययः नञ् समासः अमृतम् इति लभ्यते। अनन्तरम् अंशुः इति पदं वर्तते। अशधातोः कुप्रत्यये अंशुः इति शब्दः। अमृतानि अंशवः यस्य सः अमृतांशुः इति पदं लभ्यते। इदं पदं चन्द्रस्य वाचकं पदं भवति। अमृतांशुर्नाम चन्द्रः। अमृतांशोः उद्भवः यस्मात् भवति सः अमृतांशोद्भवः इति शब्देन भगवान् स्तूयते। अमृतांशोद्भवाय नमः इति चतुर्थ्यन्तप्रयोगो भवति। ततः परं भानुः इति शब्दः। भाति इति भानुः। भाति स्वयं प्रकाशते इत्यर्थः। तमेव भान्तमनुभाति सर्वम् इति श्रुतिर्वर्तते, मुण्डकश्रुतिर्वर्तते। भाधातोः नुप्रत्ययः भानुः, भानवे नमः इति प्रयोक्तव्यम्। अनन्तरं शशबिन्दुः। शशः इत्यत्र शशधातोः शश प्लुतगतौ इति धातुः, तस्य अच् प्रत्यये शशः इति। शशधातोः अच् प्रत्यये शशः इति रूपम्। अनन्तरं बिन्दुः इति पदं वर्तते। बिधि अवयवे इति अवयवार्थकः कश्चन धातुः बिधि धातुः इति भवति, नुमागमः भवति। बिन्दुः इति उप्रत्ययः बिन्दुः इति। शशैव बिन्दुः यस्य सः शशबिन्दुः इति चन्द्रस्य वाचकः शब्दः। तत्र कवीनां प्रसिद्धिरस्ति, चन्द्रबिम्बे यत् किञ्चित् चिह्नं दृश्यते तत् शशसदृशम् इति, शशेन सदृशम् इति कृत्वा अत एव शशी इत्यपि चन्द्रस्य अपरं नाम वर्तते। तस्मात् इदमपि तथैव शशैव शशतुल्यः बिन्दुः लक्ष्म चिह्नं यस्य भवति सः शशबिन्दुः चन्द्रः। तत्र चन्द्ररूपेण भगवान् प्रजाः अनुगृह्णाति रात्रिकाले विशिष्य इति भगवान् शशबिन्दुः इति उपचारं कृत्वा शशबिन्दुशब्दस्य उपचारेण भगवति प्रयोगः क्रियते इत्येवं शशबिन्दुः इति नाम। शशबिन्दवे नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अनन्तरं सुरेश्वरः। तत्र सुराणाम् ईश्वरः सुरेश्वरः इति केवलं षष्ठी तत्पुरुषसमासः। सुराः इत्युक्ते शोभनं ददाति इति, शोभनं राति ददाति इति सुराः इति एकः विग्रहः। सु इत्यस्य शोभनम् इत्यर्थं स्वीकृत्य अयं विग्रहः क्रियते। यतः प्रकारान्तरेण अयं शब्दः पूर्वमेव निरूपितः, इदानीं प्रकारान्तरेण निरूप्यते। शोभनं ददाति, शोभनं राति। रादाने इति धातुः वर्तते, ततः वरच् प्रत्ययः। न ईश्वरः इत्यत्र वरच् प्रत्ययः। अत्र राधाने इति धातोः कप्रत्ययः सुरः इति लभ्यते। सुरः तुष्टु ददाति, राति इति सुरः इति कप्रत्ययान्तशब्दः। ईश्वरः इत्यत्र ईश धातोः वरच् प्रत्ययः ईश्वरः इति। सुराणाम् ईश्वरः सुरेश्वरः, सुराणामपि नियन्ता इत्यर्थः। सर्वेषां देवानाम् अधिपतिः इत्यर्थे सुरेश्वरशब्दः भगवत्पर्यायत्वेन प्रयुज्यते। सुरेश्वराय नमः इति चतुर्थ्यां प्रयोगो भवति। अनन्तरम् औषधम् इति। औषधम् इत्यत्र उषदाहे इति धातुः। तस्मात् धातोः घञ् प्रत्यये ओषः
इति रूपं लभ्यते। ओषः धीयते अत्र इति ओषधिः इत्येवं व्युत्पत्तिः प्रदर्श्यते। कि प्रत्ययः धान्यधातोः कर्मणि वा अधिकरणे अधिकरणार्थे इत्येव स्वीकर्तव्यम्। अधिकरणार्थे कि प्रत्ययः ओषधिः इति लभ्यते। ओषोधीयते अस्मिन् इत्योषधिः औषधम् इत्येव। ओषधिरेव औषधं। स्वार्थे अण् प्रत्ययः। तस्य अर्थस्तु भेषजम् इति तु लोके प्रसिद्धम्। औषधं नाम भेषजम्। रोगनिवृत्तिसाधनम् इत्यर्थे लोके औषधशब्दः प्रयुक्तः। प्रकृते तु भगवान् औषधं भवति इत्युक्ते सर्वस्य संसाररोगस्य भवरोगस्य निवृत्त्यर्थं, संसारस्यैव निवृत्त्यर्थं मोक्षं प्रयच्छन् भगवान् संसाररोगस्य औषधत्वेन अस्माभिः कल्पयितुं शक्यते। तथैव प्रकल्पनं कृत्वा औषधम् इति भगवन्नाम स्वीक्रियते। औषधाय नमः इति प्रयोक्तव्यं। ततः परं जगतस्सेतुः, अस्यापि शब्दस्य प्रायेण स एव अर्थो भवति। जगतस्सेतुः, जगतः तरणसाधनं, संसारतरणस्य साधनम् इत्येव जगतस्सेतुः इत्यस्य अर्थः। सेतुः यथा नद्याः तरणाय उपयुज्यते तद्वत् भगवान् स्वकृत अनुग्रहद्वारा अथवा भगवत्तत्त्वज्ञानद्वारा संसारनिवृत्त्यर्थम् उपकरोति इति कृत्वा जगतस्सेतुः इत्युच्यते। सेतुः इत्यत्र शीञ् बन्धने इति धातुः, बध्यते इति सेतुः, बध्यते इति सेतुः। शीञ् बन्धने इति धातोः तुन् प्रत्ययः नद्याः उपरि बध्यमानत्वात् नदीतरणसाधनत्वेन सेतुः इत्युच्यते। जगतस्सेतवे नमः। जगतः इति पृथक् पदं, परन्तु जगतस्सेतुः इत्येकं नाम। तस्मात् जगतस्सेतवे नमः इति चतुर्थ्यां प्रयोक्तव्यम्। अनन्तरम् अन्तिमं नाम सत्यधर्मपराक्रमः इति। सत्याः धर्मपराक्रमाः अस्य इति सत्यधर्मपराक्रमः। सत्याः यथावस्थिताः, सत्यं नाम यथावस्थितम्, अव्यभिचारी, अपरिणामी इत्यर्थः सत्यं। सत्याः अवितथाः परमार्थभूताः धर्मपराक्रमाः अस्य इति सत्यधर्मपराक्रमः इति पदं लभ्यते। धर्मश्च पराक्रमश्च धर्मपराक्रमाः, धर्मश्च पराक्रमाश्च धर्मपराक्रमाः, अथवा धर्माश्च पराक्रमश्च धर्मपराक्रमाः। धर्माश्च इति बहुविधाः धर्माः अत्र ग्रहीतुं शक्यन्ते। धृञ् धातोः मन् प्रत्ययः धर्मः इति शब्दो भवति। परा उपसर्गपूर्वक क्रमधातोः घञ् प्रत्यये पराक्रमः इति शब्दो भवति। पराक्रमशब्दस्य वीर्यम् इत्यर्थः। पराक्रमशब्दस्य केवलं वाच्यार्थो न स्वीक्रियते, किन्तु रूढ्या वीर्यम् इत्यर्थो गृह्यते। तथा च धर्मादयः ये धर्मज्ञान ऐश्वर्यादयः ये गुणाः, तेन सह वीर्यञ्च यस्य अतिशयेन वर्तते स भगवान् सत्यधर्मपराक्रमः। धर्मपराक्रमः इत्युच्यते। अनन्तरं सत्याः धर्मपराक्रमाः यस्य वर्तन्ते स भगवान् सत्यधर्मपराक्रमः इति स्तूयते। सत्यधर्मपराक्रमाय नमः।